स्टार्ट ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योतिर्नमोऽस्तुते। कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः। कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा। ऋग्वेदो यजुर्वेदः सामवेदो विदर्भणः अङ्गैश्च सहिताः सर्वे कलशाम्बुसमाश्रिताः। गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कुरुचासनम् आचमनम्। ॐ केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा। ॐ गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम्। ॐ श्रीमहागणपतये नमः। आगमार्थं तु देवानां गमनार्थं तु रक्षसां पूर्वेदन्तारवं तत्र देवताह्वानलाञ्छनम्। सङ्कल्पः मम उपात्त समस्तदुरितक्षयद्वारा श्रीगुरोः प्रसादसिद्ध्यर्थं दृढज्ञानवैराग्यसिद्ध्यर्थं च श्रीगुरुपादपूजां करिष्ये। देहो देवालयः प्रोक्तो जीवो देवः सनातनः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत्। स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकं तावत् त्वं प्रीतिभावेन प्रतिमायां स्थिरो भव। वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु। ध्यानं ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम्। एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। ब्रह्मविद्याप्रदातारं श्रीशङ्करभगवत्पादं ध्यायामि आवाहयामि। आसनम् ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सर्वव्यापिने श्रीशङ्करभगवत्पादाय नमः। आसनं समर्पयामि। पूर्णकुम्भः अन्तः पूर्णो बहिः पूर्णः पूर्णकुम्भ इवार्णवे अन्तः शून्यो बहिः शून्यः शून्यकुम्भ इवाम्बरे। पूर्णाय सद्गुरवे नमः। पूर्णकुम्भं समर्पयामि। पाद्यम् यत्पादपङ्कजद्वन्द्व ग्रहणेन मुमुक्षवः तुरीयं पादमीप्सन्ति तस्मै श्रीगुरवे नमः। तुरीयपादप्रापकाय श्रीशङ्करभगवत्पादाय नमः। पाद्यं समर्पयामि।
अर्घ्यम् अलब्ध्वातिशयं यस्मात् व्यावृत्तास्तमबाधयः गरीयसे नमस्तस्मै अविद्याग्रन्थिभेदिने अविद्यानाशकाय श्रीशङ्करभगवत्पादाय नमः। अर्घ्यं समर्पयामि। स्नानम् यच्छुद्धवाक्यतीर्थेषु स्नाताः पुण्यान् मुमुक्षवः विरजा ब्रह्म गच्छन्ति तस्मै श्रीगुरवे नमः। महावाक्योपदेशकर्त्रे श्रीशङ्करभगवत्पादाय नमः। स्नानं समर्पयामि। वस्त्रम् मूलं तरो केवलमाश्रयन्तः पाणिद्वयं भोक्तुममत्रयन्तः पन्थामिव श्रीमपि कुत्सयन्तः कौपीनवन्तः खलु भाग्यवन्तः। कृतकृत्याय श्रीशङ्करभगवत्पादाय नमः। वस्त्रं समर्पयामि। गन्धः विप्राणां विनयो ह्येषः शमः प्राकृत उच्यते दमः प्रकृतिदान्तत्वात् एवं विद्वान् शमं व्रजेत्। प्रकृतिशान्ताय सद्गुरवे नमः। शीतान् गन्धान् समर्पयामि। कुङ्कुमम् श्रोत्रियो वृजिनो काम हतो यो ब्रह्मवित्तमः ब्रह्मण्युपरतः शान्तः निरिन्धनैवानलः। विरक्ताय सद्गुरवे नमः। हरिद्रा कुङ्कुमं समर्पयामि। पुष्पमाला येन षड्लिङ्गसूत्रेण कृता तात्पर्यमालिका वेदान्तवाक्यपुष्पेभ्यः तस्मै श्रीगुरवे नमः। वेदान्ततात्पर्यबोधकाय श्रीशङ्करभगवत्पादाय नमः। पुष्पमालिकां समर्पयामि। अर्चना भावाद्वैतं सदा कुर्यात् क्रियाद्वैतं न कर्हिचित् अद्वैतं त्रिषु लोकेषु नाद्वैतं गुरुणा सह। परमपूज्याय श्रीशङ्करभगवत्पादाय नमः। पुष्पैः पूजयामि। नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमथास्य शिष्यं श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यं तं तोटकं वार्तिककारमन्यान् अस्मद्गुरून् सन्ततमानतोऽस्मि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रीदक्षिणामूर्तिसुदेशिकेन्द्रं द्वैपायनं सूत्रकृतं मुनीन्द्रं श्रीशङ्करं भाष्यकृतं यतीन्द्रं मद्देशिकं चापि नमामि विद्ये। ॐ श्रीशङ्कराचार्यवर्याय नमः। ॐ ब्रह्मज्ञानप्रदायकाय नमः। ॐ अज्ञानतिमिरादित्याय नमः। ॐ सुज्ञानाम्बुदिचन्द्रमसे नमः। ॐ वर्णाश्रमप्रतिष्ठात्रे नमः। ॐ श्रीमते नमः। ॐ मुक्तिप्रदायकाय नमः। ॐ शिष्योपदेशनिरताय नमः। ॐ भक्ताभीष्टप्रदायकाय नमः। ॐ सूक्ष्मतत्त्वरहस्यज्ञाय नमः। ॐ कार्याकार्यप्रबोधकाय नमः। ॐ ज्ञानमुद्राञ्चितकराय नमः। ॐ शिष्यवृत्तापहारकाय नमः। ॐ पारिव्राजाश्रमोद्धर्त्रे नमः। ॐ सर्वतन्त्रस्वतन्त्रधीये नमः। ॐ अद्वैतस्थापनाचार्याय नमः।
ॐ साक्षात् शङ्कररूपभृते नमः। ॐ षण्मदस्थापनाचार्याय नमः। ॐ त्रयीमार्गप्रकाशकाय नमः। ॐ वेदवेदान्ततत्त्वज्ञाय नमः। ॐ दुर्वादिमतखण्डनाय नमः। ॐ वैराग्यनिरताय नमः। ॐ शान्ताय नमः। ॐ संसारार्णवतारकाय नमः। ॐ प्रसन्नवदनाम्भोजाय नमः। ॐ परमार्थप्रकाशकाय नमः। ॐ पुराणस्मृतिसारज्ञाय नमः। ॐ नित्यतृप्ताय नमः। ॐ महते नमः। ॐ शुचये नमः। ॐ नित्यानन्दाय नमः। ॐ निरातङ्काय नमः। ॐ निस्सङ्गाय नमः। ॐ निर्मलात्मकाय नमः। ॐ निर्ममाय नमः। ॐ निरहङ्काराय नमः। ॐ विश्ववन्द्यपदाम्बुजाय नमः। ॐ सत्त्वप्रधानाय नमः। ॐ सद्भावाय नमः। ॐ सङ्ख्यातीतगुणोज्ज्वलाय नमः। ॐ अनघाय नमः। ॐ सारहृदयाय नमः। ॐ सुधिये नमः। ॐ सारस्वतप्रदाय नमः। ॐ सत्यात्मने नमः। ॐ पुण्यशीलाय नमः। ॐ साङ्ख्ययोगविचक्षणाय नमः। ॐ तपोरासये नमः। ॐ महातेजसे नमः। ॐ गुणत्रयविभागविदे नमः। ॐ कलिज्ञाय नमः। ॐ कालधर्मज्ञाय नमः। ॐ तमोगुणनिवारकाय नमः। ॐ भगवते नमः। ॐ भारतीजेत्रे नमः। ॐ शारदाह्वानपण्डिताय नमः। ॐ धर्माधर्मविभागज्ञाय नमः। ॐ लक्ष्यभेदप्रदर्शकाय नमः। ॐ नादबिन्दुकलाभिज्ञाय नमः। ॐ योगिहृत्पद्मभास्कराय नमः। ॐ अतीन्द्रियज्ञाननिधये नमः। ॐ नित्यानित्यविवेकवते नमः। ॐ चिदानन्दाय नमः। ॐ चिन्मयात्मने नमः। ॐ परकायप्रवेशकृते नमः। ॐ अमानुषचरित्राढ्याय नमः। ॐ क्षेमदायिने नमः। ॐ क्षमाकराय नमः। ॐ भव्याय नमः। ॐ भद्रप्रदाय नमः। ॐ भूरिमहिम्ने नमः। ॐ विश्वरञ्जकाय नमः। ॐ स्वप्रकाशाय नमः। ॐ सदाधाराय नमः। ॐ विश्वबन्धवे नमः। ॐ शुभोदयाय नमः। ॐ विशालकीर्तये नमः। ॐ वागीशाय नमः। ॐ सर्वलोकहितोत्सुकाय नमः। ॐ कैलासयात्रा सम्प्राप्तचन्द्रमौलि प्रपूजकाय नमः। ॐ काञ्च्यां श्रीचक्रराजाख्य इन्द्रस्थापनदीक्षिताय नमः। ॐ श्रीचक्रात्मकताटङ्कतोषिताम्बा मनोरथाय नमः। ॐ श्रीब्रह्मसूत्रोपनिषद्भाष्यादि ग्रन्थकल्पकाय नमः। ॐ चतुर्दिक्चतुराम्नाय प्रतिष्ठात्रे नमः। ॐ महामतये नमः। ॐ द्विसप्ततिमतोच्छेत्रे नमः। ॐ सर्वदिग्विजयप्रभवे नमः। ॐ काषाय वसनोपेताय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ ज्ञानात्मकैकदण्डाढ्याय नमः। ॐ व्याससन्दर्शनप्रीताय नमः। ॐ भगवत्पादसन्नकाय नमः। ॐ चतुष्षष्टिकलाभिज्ञाय नमः। ॐ सौन्दर्यलहरी मुख्यबहुस्तोत्रविधायकाय नमः।
ॐ श्रीमन्मण्डलमिश्राख्य स्वयंभूजयसन्नुताय नमः। ॐ तोटकाचार्यसम्पूज्याय नमः। ॐ पद्मपादार्चिताङ्घ्रिकाय नमः। ॐ हस्तामलकयोगीन्द्रब्रह्मज्ञानप्रदायकाय नमः। ॐ सुरेश्वराख्यसच्चिष्यसन्न्यासाश्रमदायकाय नमः। ॐ निर्व्याजकरुणामूर्तये नमः। ॐ जगत्पूज्याय नमः। ॐ जगद्गुरवे नमः। ॐ भेरीपटहवाद्यादिराजलक्षणलक्षिताय नमः। ॐ सकृत्स्मरणसन्तुष्टाय नमः। ॐ सर्वज्ञाय नमः। ॐ ज्ञानदायकाय नमः। ॐ श्रीशङ्करभगवत्पादाय नमः। अष्टोत्तरशतनामार्चनं पूजां समर्पयामः। पुष्पाणि च समर्पयामः। धूपः चन्दनागरुधूपेन सुगन्धो मारुतो यथा यस्य सङ्गादहं धन्यः तस्मै श्रीगुरवे नमः। सत्पुरुषाय श्रीशङ्करभगवत्पादाय नमः। धूपमाग्रापयामि। दीपः आवृतस्वस्वरूपाणां त्रितापक्लिष्टदेहिनां शास्त्रवाक्यार्थदीपेनावृतिनाशकमाश्रये। आवृतिनाशकाय श्रीशङ्करभगवत्पादाय नमः। दीपं दर्शयामि। नैवेद्यम् क्षुत्पिपासान्यबाधिर्य कामक्रोधादयो किलाः लिङ्गदेहगता एते यलिङ्गस्य न विद्यते। क्षुत्पिपासारहिताय श्रीशङ्करभगवत्पादाय नमः। इदं सर्वं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ श्रीब्रह्मणे स्वाहा। नैवेद्यं निवेदयामि। हस्तौ प्रक्षालयामि। पादौ प्रक्षालयामि। ॐ श्रीशङ्करभगवत्पादाय नमः। नीराजनम् हिरण्मये परे कोशे विरजं ब्रह्मनिष्कलं तच्छुभ्रं ज्योतिषां ज्योतिः तद्यदात्मविदो विदुः। न तत्र सूर्यो भाति न चन्द्रतारकम् नेमा विद्युतो भान्ति कुतोऽयमग्निः। तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वमिदं विभाति। ज्योतिस्वरूपाय श्रीशङ्करभगवत्पादाय नमः। नीराजनं सन्दर्शयामि। मङ्गलं गुरुदेवाय महनीयगुणात्मने सर्वलोकशरण्याय साधुरूपाय मङ्गलम्। ॐ श्री सद्गुरवे नमः। नीराजनं सन्दर्शयामि।
शङ्कराय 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 मङ्गलम् शङ्करी मनोहराय शाश्वताय मङ्गलम् शङ्कराय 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 मङ्गलम् शङ्करी मनोहराय शाश्वताय मङ्गलम् सुन्दराय मङ्गलम् सनातनाय मङ्गलम् सुन्दराय मङ्गलम् सनातनाय मङ्गलम् चिन्मयाय तन्मयाय सन्मयाय मङ्गलम् चिन्मयाय तन्मयाय सन्मयाय मङ्गलम् अनन्ताय मङ्गलम् चिरन्तनाय मङ्गलम् अनन्ताय मङ्गलम् चिरन्तनाय मङ्गलम् निरन्तराय मङ्गलम् पुरन्दराय मङ्गलम् निरन्तराय मङ्गलम् पुरन्दराय मङ्गलम् अचञ्चलाय मङ्गलम् अचिन्तनाय मङ्गलम् अचञ्चलाय मङ्गलम् अचिन्तनाय मङ्गलम् जगत्शिवाय मङ्गलम् नमः शिवाय मङ्गलम् जगत्शिवाय मङ्गलम् नमः शिवाय मङ्गलम् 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 आनन्दमङ्गलम् मङ्गलम् मङ्गलम् आनन्दमङ्गलम् मङ्गलम् मङ्गलम् दयानन्दमङ्गलम् मङ्गलम् मङ्गलम् दयानन्दमङ्गलम् मङ्गलम् मङ्गलम् सदात्मानन्दमङ्गलम् मङ्गलम् मङ्गलम् सदात्मानन्दमङ्गलम् ఈరోజు భాష్యం చదువుతారు. మనము ప్రస్థానత్రయం అంటే భగవద్గీత, ఉపనిషత్తు ఇంకా బ్రహ్మసూత్ర భాష్యము కొంచెం కొంచెం నేర్చాలి. ముందుగా ఉపనిషత్తు ఈశావాస్య ఉపనిషత్తు భాష్యం చదువుతారు. ఓం पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 ॐ ईशावास्यमित्यादयः मन्त्राः कर्मसु अविनियुक्ताः तेषाम् अकर्मशेषस्य आत्मनः याथात्म्यप्रकाशकत्वात् याथात्म्यं च आत्मनः शुद्धत्वा पापविद्धत्वैकत्व नित्यत्वा शरीरत्व सर्वगतत्वादि वक्ष्यमाणं तच्च कर्मणा विरुध्येत इति युक्तः एव एषां कर्मसु अविनियोगः न हि एवं लक्षणम् आत्मनः याथात्म्यम् उत्पाद्यं विकार्यम् आप्यं संस्कार्यं कर्तृभोक्तृरूपं वा येन कर्मशेषता स्यात् सर्वासाम् उपनिषदाम् आत्मयाथात्म्यनिरूपणेन एव उपक्षयात् गीतानां मोक्षधर्माणां च एवं परत्वात् तस्मात् आत्मनः अनेकत्वा कर्तृत्वा भोक्तृत्वादि च अशुद्धत्वा पापविद्धत्वादि च उपादाय लोकबुद्धिसिद्धिं कर्माणि विहितानि यः हि कर्मफलेन अर्थी दृष्टेन ब्रह्मवर्चसादिना अदृष्टेन स्वर्गादिना च द्विजातिः अहं न कानकुब्जत्वादि अनधिकारप्रयोजकधर्मवान् इति आत्मानं मन्यते सः अधिक्रियते कर्मसु इति हि अधिकारविदः वदन्ति तस्मात् एते मन्त्राः आत्मनः याथात्म्यप्रकाशनेन आत्मविषयं स्वाभाविकम् अज्ञानं निवर्तयन्तः
शोकमोहादि संसार धर्म विच्छित्ति साधनम् आत्मैकत्वादि विज्ञानम् उत्पादयन्ति इति एवम् उक्तादिकार्याभिधेय सम्बन्ध प्रयोजनान् मन्त्रान् संक्षेपतः व्याख्यास्यामः। ओम शांति शांति शांति। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्री गुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चित् सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः विस्मातीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च ज्ञापनं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव
त्वमेव सर्वं मम देवदेव त्वमेव सर्वं मम देवदेव ಭಗವದ್ಗೀತಾ ಭಾಷ್ಯವು ಪಾಠ ॐ नारायण परो व्यक्तात् अण्डमव्यक्तसम्भवम् अण्डस्यान्तस्त्विमे लोकाः सप्तद्वीपा च मेदिनी स भगवान् सृष्ट्वा इदं जगत् तस्य च स्थितिं चिकीर्षुः मरीच्यादीन् अग्रे सृष्ट्वा प्रजापतीन् प्रवृत्तिलक्षणं धर्मं ग्राहयामास वेदोक्तं ततः अन्यान् च सनकसनन्दनादीन् उत्पाद्य निवृत्तिलक्षणं धर्मं ज्ञानवैराग्यलक्षणं ग्राहयामास द्विविधो हि वेदोक्तो धर्मः प्रवृत्तिलक्षणः निवृत्तिलक्षणः च जगतः स्थितिकारणं प्राणिनां साक्षात् अभ्युदय निःश्रेयस हेतुः यः सः धर्मः ब्राह्मणाद्यैः वर्णिभिः आश्रमिभिः च श्रेयोक्तिभिः अनुष्ठीयमानः ॐ शान्ति शान्ति शान्तिः ಬ್ರಹ್ಮಸೂತ್ರ ಭಾಷ್ಯವು ॐ सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् नमामि भगवत्पादम् शङ्करं लोकशङ्करम् शङ्करं शङ्कराचार्यं केशवं बादरायणम् सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः अथ अध्यासभाष्यं युष्मदस्मत्प्रत्ययगोचरयोः विषयविषयिनोः तमः प्रकाशवद्विरुद्धस्वभावयोः इतरेतरभावानुपपत्तौ सिद्धायां तद्धर्माणाम् अपि सुतरामितरेतरभावानुपपत्तिः इत्यतः अस्मत्प्रत्ययगोचरे विषयिणि चिदात्मके युष्मत्प्रत्ययगोचरस्य विषयस्य तद्धर्माणां च अध्यासः तद्विपर्ययेण विषयिणस्तद्धर्माणां च विषये अध्यासः मिथ्या इति भवितुं युक्तम् तथापि अन्योन्यस्मिन् अन्योन्यात्मकताम् अन्योन्यधर्मांश्च अध्यस्य इतरेतरा विवेकेन अत्यन्तविविक्तयोः धर्मधर्मिणोः मिथ्याज्ञाननिमित्तः सत्यानृते मिथिने कृत्य अहमिदं ममेदम् इति नैसर्गिकोऽयं लोकव्यवहारः आह कोऽयमध्यासो नाम इति उच्यते स्मृतिरूपः परत्र पूर्वदृष्टावभासः ॐ शान्ति शान्ति शान्तिः तोटकाष्टकम्
विदिताखिलशास्त्रसुधा जलधे महितोपनिषत्कथितार्थनिधे हृदये कलये विमलं चरणं भवशङ्करदेशिक मे शरणम् भवशङ्करदेशिक मे शरणम् करुणावरुणालय पालय मां भवसागरदुःखविदूनहृदम् रचयाखिलदर्शनतत्त्वविदं भवशङ्करदेशिक मे शरणम् भवशङ्करदेशिक मे शरणम् भवता जनता सुहिता भविता निजबोधविचारणचारुमते कलयेश्वर जीव विवेकविदं भवशङ्करदेशिक मे शरणम् भवशङ्करदेशिक मे शरणम् भव एव भवानिति मे नितरां समजायत चेतसि कौतुकिता मम वानय मोहमहाजलधिं भवशङ्करदेशिक मे शरणम् भवशङ्करदेशिक मे शरणम् सुकृतेऽधिकृते बहुधा भवतो भविता समदर्शनलालसता अतिदीनमिमं परिपालय मां भवशङ्करदेशिक मे शरणम् भवशङ्करदेशिक मे शरणम् जगतीमवितुं कलिताकृतयो विचरन्ति महामहसच्छलतः अहिमांसुरिवात्र विभासि गुरो भवशङ्करदेशिक मे शरणम् भवशङ्करदेशिक मे शरणम् गुरुपुङ्गवपुङ्गवकेतनते समतामयतां न हि कोऽपि सुधीः शरणागतवत्सलतत्त्वनिधे भवशङ्करदेशिक मे शरणम् भवशङ्करदेशिक मे शरणम् विदिता न मया विशदैककला न च किञ्चन काञ्चनमस्ति गुरो द्रुतमेव विधेहि कृपां सहजां भवशङ्करदेशिक मे शरणम् भवशङ्करदेशिक मे शरणम् भवशङ्करदेशिक मे शरणम् मंत्रपुष्पम् योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवते य एवं वेद योपायतनं वेद आयतनवान् भवते यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्तमहेश्वरः। ॐ श्री शंकर भगवत्पादाय नमः। मंत्रपुष्पं समर्पयामः। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माहं पापात्मा पापसम्भवः। त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति
त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर। ॐ श्री शंकर भगवत्पादाय नमः। प्रदक्षिण नमस्कारान् समर्पयामः। क्षमा प्रार्थना। मंत्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मया देव परिपूर्णं तदस्तु ते। अस्माभिर्वादावाहितं श्रीशङ्करभगवत्पाददेवं यथास्थानं प्रतिष्ठापयामि। पुनरागमनाय च कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामः। శాంతి మంత్రాలు దశ శాంతి మంత్రాలు ఉంటాయి. ఓం శన్నో మిత్రశం వరుణః శన్నో భవత్వర్యమా శన్న ఇంద్రో బృహస్పతిః శన్నో విష్ణురురుక్రమః నమో బ్రహ్మణే నమస్తే వాయో त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। यश्छन्दसां वृषभो विश्वरूपः छन्दोभ्योऽधिवृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय। ॐ शान्ति शान्ति शान्तिः। अहं वृक्षस्य रेरिव कीर्तिपृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणगं सवर्चसं सुमेधा अमृतोक्षितः इति त्रिशङ्कोर्वेदानुवचनम्। ॐ शान्ति शान्ति शान्तिः। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। आप्यायन्तु ममाङ्गानि वाक्प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्याम् मा ब्रह्म निराकरोत् अनिराकरणमस्त्वनिराकरणं मे अस्तु तदात्मनि निरतेय उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु। ॐ शान्ति शान्ति शान्तिः। वाङ् मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितम् आविराविर्मयेधि वेदस्य म आणीस्तः श्रुतं मे मा प्रहासीः अनेनाधीतेन अहोरात्रान् सन्धदामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु
अवतु माम् अवतु वक्तारम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः भद्रं नो अभिवादयामनः ॐ शान्ति शान्ति शान्तिः भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागंसस्तनूभिः विषेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः यो ब्रह्माणं विदधाति पूर्वं यो वै वेदागुंश्च प्रहिणोति तस्मै तगुंहदेवमात्मबुद्धिप्रकाशं मुमुक्षुर्वै शरणमहं प्रपद्ये ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमय ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ हरिः